दशकं 74 सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैः यातः पुरीम् ईक्षितुं प्रापो राजपदं चिरश्रुतिद्रुत व्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिगणैः आकृष्यमाणो किम् त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवद्दृष्टिवत् हारण्यस्त्वदुरस्तलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योलसिता कचौघरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रकर्षाद्भुतव्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटिं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमकृताः सोऽप्यापपुण्यां गतिं भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेत सुकृतं को वेद जीवात्मनां मालाभिस्तबकैस्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पति पुनर्दृष्ट्वाङ्गरागे तया धत्ते साधु किलाङ्गरागमददाः तस्यामहान्तं हृदि चित्तस्तां ऋजुतामतप्रदयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं वदः यतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन् आलेपदात्र्यादया दूरात् कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागम महाहर्षोल्लसद्देवकी वक्षोजप्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरदनोर्मामेति वादात् पुरः प्रागृह्णा समरोपय किल समाक्राङ्क्षीरभाङ्क्षीरपि श्वक्कं सक्षपणोऽसवत्स्य पुरतः प्रारम्भतुर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपतुस्तदुदितः कोदण्डखण्डद्वयी चण्डाभ्यागतरक्षिपूरुषरवैः उत्कूलितो भूत्वया शिष्टैः दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं केदं वदन् प्रस्वपन् आनन्दन् अवतारकार्यघटनाद् वातेश संरक्ष मां सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।